अथ षट्पञ्चाशः सर्गः। एवमुक्तो वसिष्ठेन विश्वामित्रो महाबलः आग्नेयमस्त्रमुद्दिश्य तिष्ठ तिष्ठेति चाब्रवीत्। ब्रह्मदण्डम् समुद्यम्य कालदण्डमिवापरम्। वसिष्ठो भगवान् क्रोधादिदम् वचनमब्रवीत्। क्षत्रबन्धो स्थितोऽस्म्येष यद्बलम् तद्विदर्शय। नाशयाम्यद्यते दर्पम् शस्त्रस्य तव गाधि च। क्व च ते क्षत्रियबलम् क्व च ब्रह्मबलम् महत्। पश्य ब्रह्मबलम् दिव्यम् मम क्षत्रियपांसना। तस्यास्त्रम् गाधिपुत्रस्य घोरमाग्नेयमुत्तमम्। ब्रह्मदण्डेन तच्छान्तमग्नेर्वेग इवाम्भसा। वारुणम् चैव रौद्रम् च ऐन्द्रम् पाशुपतम् दधा। ऐशीकम् चापि चिक्षेप कुपितो गाधिनन्दनः। मानवम् मोहनम् चैव गान्धर्वम् स्वापनम् तथा। जृम्भणम् मादनम् चैव सन्तापनविलापने। शोषणम् दारणम् चैव वज्रमस्त्रम् सुदुर्जयम्। ब्रह्मपाशम् कालपाशम् वारुणम् पाशमेव च। पिनाकमस्त्रम् दयितम् शुष्कार्द्रे अशनी तथा। दण्डास्त्रमथ पैशाचम् क्रौञ्चमस्त्रम् तथैव च। धर्मचक्रम् कालचक्रम् विष्णुचक्रम् तथैव च। वायव्यम् मथनम् चैव अस्त्रम् हयशिरस्तथा। शक्तिद्वयम् च चिक्षेप कङ्कालम् मुसलम् तथा। वैद्याधरम् महास्त्रम् च कालास्त्रमथ दारुणम्। त्रिशूलमस्त्रम् घोरम् च कापालमथ कङ्कणम्। एतान्यस्त्राणि चिक्षेप सर्वाणि रघुनन्दन। वसिष्ठे जपताम् श्रेष्ठे तदद्भुतमिवाभवत्। तानि सर्वाणि दण्डेन ग्रसते ब्रह्मणः सुतः। तेषु शान्तेषु ब्रह्मास्त्रम् क्षिप्तवान् गाधिनन्दनः। तदस्त्रमुद्यतम् दृष्ट्वा देवाः साग्निपुरोगमाः। देवर्षयश्च सम्भ्रान्ता गन्धर्वाः समहोरगाः। त्रैलोक्यमासीत् सन्त्रस्तम् ब्रह्मास्त्रे समुदीरिते। तदप्यस्त्रम् महाघोरम् ब्राह्मम् ब्राह्मेण तेजसा। वसिष्ठो ग्रसते सर्वम् ब्रह्मदण्डेन राघव। ब्रह्मास्त्रम् ग्रसमानस्य वसिष्ठस्य महात्मनः। त्रैलोक्यमोहनम् रौद्रम् रूपमासीत् सुदारुणम्। रोमकूपेषु सर्वेषु वसिष्ठस्य महात्मनः। मरीच्य इव निष्पेतुरग्नेर्धूमाकुलार्चिषः। प्राज्वलद्ब्रह्मदण्डश्च वसिष्ठस्य करोद्यतः। विधूम इव कालाग्नेर्यमदण्ड इवापरः। ततोऽस्तु वन्मुनिगणा वसिष्ठम् जपताम् वरम्। अमोघम् ते बलम् ब्रह्मम् स्तेजो धारय तेजसा। निगृहीतस्त्वया ब्रह्मन् विश्वामित्रो महाबलः। अमोघम् ते बलम् श्रेष्ठलोकाः सन्तु गतव्यथाः। एवमुक्तो महातेजाः शमम् चक्रे महाबलः। विश्वामित्रो विनिकृतो विनिश्वस्येदमब्रवीत्। धिग्बलम् क्षत्रियबलम् ब्रह्मतेजो बलम् बलम्। एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे। तदेतत्प्रसमीक्ष्याहम् प्रसन्नेन्द्रियमानसः। तपो महत्समास्थास्ये यद्वै ब्रह्मत्वकारणम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 56 सर्गः।